नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं विशाखादत्तस्य राघवानन्दम् इत्याख्यस्य नाटकस्य 29 भागस्य विषये आलोचनां करिष्यामः। अतः अयान्तु विषयारम्भं करिष्यामः। राघवानन्दं कीदृशं काव्यं भवति? दृश्यकाव्यं। राघवानन्दं रूपकं केन रचितं? विशाखादत्तेन। राघवानन्दं नाटकं काभ्यां स्मृतं रामचन्द्रगुणचन्द्राभ्यां नाट्यदर्पणे स्मृतम्। अद्य एतावत्पर्यन्तं 29 भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः 30 भागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।